श्री हनुमत रक्षा स्तोत्रम् वामे करे वैरिविदं वहन्तं शैलं परे श्रृंखलहारटंकं ददानमक्षाक्ष सुवर्णवर्णम् भजे ज्वलतकुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिसङ्कासमुदारभुजविक्रमम् कन्दर्पकोटिलावर्ण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकलये मारुतात्मजम् वामहस्ते महाकृच्छदशास्य करमर्दनम् उद्यद्विक्षणको दण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विविजं च कृन्ताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्रीहनुमत्रक्षास्तोत्रं सम्पूर्णम्। वामे करे वैरिभिदं वहन्तं शैलं परे श्रृंखलहारटंकं ददानमक्षाक्षसुवर्णवर्णम् भजे ज्वलतकुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिसङ्कासमुदारभुजविक्रमम् कन्दर्पकोटिलावर्ण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकलये मारुतात्मजम् वामहस्ते महाकृच्छदशास्य करमर्दनम् उद्यद्विक्षणको दण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विविजं च कृन्ताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्रीहनुमत्रक्षास्तोत्रं सम्पूर्णम्। वामे करे वैरिभिदं वहन्तं शैलं परे श्रृंखलहारटंकं ददानमक्षाक्षसुवर्णवर्णम् भजे ज्वलतकुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादिसङ्कासमुदारभुजविक्रमम् कन्दर्पकोटिलावर्ण्यं सर्वविद्याविशारदम् श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकलये मारुतात्मजम् वामहस्ते महाकृच्छदशास्य करमर्दनम् उद्यद्विक्षणको दण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विविजं च कृन्ताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्रीहनुमत्रक्षास्तोत्रं सम्पूर्णम्।
वामे करे वैरिभिदं वहन्तं शैलं परे श्रृंखलहारटंकं ददानमक्षाक्ष सुवर्णवर्णं भजे ज्वलतकुंडलमांजनेयं पद्मरागमणिकुंडलत्विसा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनं उद्यदादिसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकलये मारुतात्मजं वामहस्ते महाकृच्छदशास्य करमर्दनं उद्यद्विक्षणको दण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विविजं च कृन्ताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्रीहनुमत्रक्षास्तोत्रं सम्पूर्णम्। वामे करे वैरिभिदं वहन्तं शैलं परे श्रृंखलहारटंकं ददानमक्षाक्षसुवर्णवर्णं भजे ज्वलतकुंडलमांजनेयं पद्मरागमणिकुंडलत्विसा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनं उद्यदादिसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीमान् हृदयानन्दं भक्तकल्पमहिरुहम् अभयं वरदं दोर्भ्याकलये मारुतात्मजं वामहस्ते महाकृच्छदशास्य करमर्दनं उद्यद्विक्षणको दण्डहनुमतं विचिन्तयेत् फटिकाभं स्वर्णकान्तिं द्विविजं च कृन्ताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति श्रीहनुमत्रक्षास्तोत्रं सम्पूर्णम्।